सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः धातुभ्यः सिद्धावस्थापन्ने भावे घञ् प्रत्यय विहितः। घञ् प्रत्ययस्य अपवादभूतौ इतोपि द्वौ प्रत्ययौ आस्ताम्। ईवर्णान्तात् धातुः अच् प्रत्ययः, रीवर्णान्तात् उवर्णान्ताच्च धातुः अप् प्रत्ययः। तथा च तस्यैव घञ् प्रत्ययस्य अपवादभूतं सूत्रम् अपवादभूतः प्रत्ययः स्त्रियां क्तिन् इति सूत्रेण विहितः। क्तिन् प्रत्ययः अपि भावे भवति। घञ् प्रत्ययः अपि भावे आसीत्, अयमपि भावे विहितः। घञ् प्रत्ययः सामान्य भावे विहितः इत्युक्ते पुंस्त्वविशिष्ट भावः भवतु, स्त्रीत्वविशिष्ट भावः भवतु, नपुंसकत्वविशिष्ट वा भावः भवतु, किन्तु क्तिन् प्रत्ययः स्त्रीत्वविशिष्ट भावे विहितः। अतः अयं क्तिन् प्रत्ययः घञ् प्रत्ययस्य अपवादभूतः वर्तते। स्त्रीत्वविशिष्ट भावे घञ् प्रत्ययः न भवति, किन्तु सामान्य भावे इतोपि घञ् प्रत्ययः भवत्येव। अनेन एतादृशी भ्रान्तिः न स्थापनीया यत् यस्मात् धातोः क्तिन् प्रत्ययः भवति तस्मात् धातोः घञ् प्रत्ययः न भवति इति भ्रान्तिं मा स्थापयन्तु। यतः स्त्रीत्वविशिष्टभावे यस्मात् धातोः क्तिन् भवति तस्मात् धातोः पुंस्त्वविशिष्टभावे घञ् प्रत्ययः भवितुं भवति। यथा किम् उदाहरणम् अत्र दत्तं, स्त्रियां क्तिन् इत्यस्य उदाहरणं कृतिः इति उदाहरणं स्तुतिः। क्रि धातोः यदि क्तिन् प्रत्ययः भवति स्त्रीत्वविशिष्टभावे तर्हि पुंस्त्वविशिष्टभावे घञोऽपि भवति। कारः, करणं कारः, करणं कारः, करणं कृतिः इति त्रयाणां प्रत्ययान्तानां शब्दानाम् अर्थः समानः एव भवति। करणं कृतिः, कृतिः कारः, कारः करणम् इति। तिन् प्रत्ययः ल्युट् प्रत्ययः घञ् प्रत्ययश्च। बहु शब्दे वर्तते स्त्रीत्वविशिष्टभावः पुंस्त्वविशिष्टभावः, अर्थदृष्ट्या न भवति अत्र भेदः इति वयं तिन् प्रत्ययस्य विचारं कृतवन्तः। इदानीं केचन क्तिन् प्रत्ययान्तः शब्दाः निपात्यन्ते। केषाञ्चन क्तिन् प्रत्ययान्तानां शब्दानां निपातनं क्रियते पाणिनिमहर्षिणा। तत्र किं निपातनं, का आवश्यकता निपातनस्य इति वयं विचारं करिष्यामः। यतः सर्वेभ्यः धातुभ्यः स्त्रीत्वविशिष्टभावे क्तिन् प्रत्ययः विहितः अस्ति न वा, तर्हि येषां निपातनं कृतमस्ति क्तिन् प्रत्ययान्तानां शब्दानां, तत्र ये धातवः तेभ्यः अपि क्तिन् प्रत्ययः प्राप्तः न वा प्राप्तः, प्राप्तः एव। तर्हि तेषां निपातनस्य का आवश्यकता, किं तत्र निपातनेन कार्यं क्रियते इति अस्य विचारः अस्माभिः कर्तव्यः। सूत्रम् उच्चारयन्तु। ऊति यूति जूति साति हेति कीर्तयश्च। ऊति यूति जूति साति हेति कीर्तयश्च। ऊति यूति जूति साति हेति कीर्तयः प्रथमा विभक्तेः बहुवचनं च इति अव्ययम्। एते षट् शब्दाः ऊतिः यूतिः जूतिः सातिः हेतिः कीर्तिः च इति षट् शब्दाः निपात्यन्ते। एतेषां शब्दानां निपातनं क्रियते। प्रातिस्विकविधिं विना सिद्धप्रक्रियस्य शब्दस्वरूपस्य निर्देशः निपातनम्। विशिष्टसूत्रेण विना येषु शब्देषु प्रक्रिया सिद्धा वर्तते, अर्थात् यः निष्पन्नः शब्दः वर्तते तस्य शब्दस्य उच्चारणम् एव भवति निपातनम्। निपातनेन कार्यत्रयं क्रियते। यद्
नियमेन प्राप्तं न वर्तते तद् निपातनेन क्रियते। अकृतस्य क्रिया यद् नास्ति तस्य करणं निपातनेन भवति। तथा च द्वितीयं कार्यं निपातनेन क्रियते यत् प्राप्तं तस्य बाधनं, प्राप्तिर्बाधनमेव च। अकृतस्य क्रिया चैव प्राप्तस्य बाधनमेव च इति। यत् प्राप्तं नास्ति तस्य तत् कार्यं क्रियते, यत् कार्यं प्राप्तं तस्य बाधः क्रियते। तथा च कुत्रचित् अधिकार्थं विवक्षा, अधिकस्य अर्थस्य इच्छा, वक्तुमिच्छा, एतत् कार्यत्रयं निपातनेन क्रियते। त्रयमेतन् निपातनात्, अधिकार्थविवक्षा च त्रयम् एतत् निपातनात्। अकृतस्य क्रिया चैव प्राप्तस्य प्राप्तिर्बाधनमेव च। अकृतस्य क्रिया चैव प्राप्तिर्बाधनमेव च अधिकार्थविवक्षा च त्रयमेतन् निपातनात्। एतत् कार्यत्रयं निपातनेन भवति। निपातनम् इत्युक्ते नियमेन विना, सूत्रेण विना यत् कार्यं क्रियते तत् निपातनं। तत् पाणिनिमहर्षिणा अत्र एते 6 शब्दाः निपातिताः। तर्हि अत्र किम् अनियमितं कार्यम्, एतद् विचारणीयम् अस्माभिः सम्प्रति। प्रथमः शब्दः वर्तते ऊति। ऊतिः इति शब्दः। अयं शब्दः कस्मात् धातोः निष्पन्नः? यद्यपि निपातनम् अत्र, किन्तु किं निपातनं कृतम् एतद् द्रष्टव्यं, विचारणीयम्। अवधातोः क्तिन् प्रत्यये कृते सति अवरक्षणादि अर्थेषु बहवः अर्थाः सन्ति। अवधातोः 10-15 अर्थाः वर्तन्ते अवधातोः। अवरक्षणे अस्मात् धातोः, रक्षणम् एकः प्रसिद्धः अर्थः तस्य धातोः। अस्मात् धातोः क्तिन् प्रत्यये सति अव ति इति स्थितिः। क्तिन् प्रत्ययस्य ति इति अवशिष्यते। अव ति इति स्थितौ अत्र किं भवति? अग्रिमेण सूत्रेण झलादि किति गिति प्रत्यये परे सति अवधातोः उपधायाः वकारस्य च स्थाने, उपधायाः वकारस्य च स्थाने ऊठ भवति। कः आदेशः भवति? ऊठ इति आदेशः भवति झलादौ किति गिति प्रत्यये परे सति। अव धातोः उपधाभूतः कः वर्णः? वकार। अव धातोः उपधाभूतः वकार। अव धातोः उपधाभूतः वर्णः वकार। अकारः। ज्ञायते न वा सम्यक् प्रकारेण? अव अन्तिमः वर्णः कः वर्तते? वकार। वकारः। उपधाभूतः वर्णः कः वर्तते? अकार। अकारः। उपधायाः अकारस्य वकारस्य च स्थाने ज्वरत्वरसृव्यवीमवामुपधायाश्च इति सूत्रेण ऊकारादेशः विधीयते। ऊकारादेशे सति प्रकृतेः सर्वथा अपलापः भवति। अवधातुः सर्वथा समाप्तः, तस्य स्थाने ऊकारः आगतः। ज्ञातं? सम्पूर्णस्य अव धातोः स्थाने ऊकारादेशः अभवत्। ऊकारादेशे सति अत्र एतदपि न चिन्तनीयं भवद्भिः यत् अलोन्त्यस्य इति परिभाषया वयम् अवधातोः अन्तिमस्य वकारस्य स्थाने एव ऊठ इति आदेशं कुर्मः इति न। तत्र स्थानिनः स्पष्टनिर्देशः वर्तते। उपधायाश्च, उपधायाः स्थाने वकारस्य च स्थाने, उभयोः स्थाने सूत्रेण ऊठ इति आदेशः विधीयते। उपरिष्टात् वकारस्यपि अनुवर्तनं भवति। उपधायाश्च इति चकारकथनेन किं ग्रहणीयं? वकारो अपि ग्रहणीयः भवति। छोः षूडनुनासिके च इत्यस्मात् सूत्रात् अत्र वकारस्यपि अनुवर्तनम्। वकारस्य स्थाने उपधायाः च स्थाने कः आदेशः भवति? ऊकार आदेशः भवति। ऊ। अतः सम्पूर्णस्य अवधातोः स्थाने ऊकार आदेशे सति ऊ अग्रे ति प्रत्ययः वर्तते। ऊति इति शब्दः निष्पन्नः भवति। अत्र किं कार्यं निपातनेन अभवत्?
वकारस्य स्थाने उठ। न निपातनं कथं तत्र सूत्रं वर्तते ज्वर त्वर श्रीव्यविममामुपधायाश्च ऊतिः इति रूपं तु अस्माभिः सूत्रेण एव साधितं तर्हि अत्र निपातनं किं निपातनं तीन प्रत्यय क्तिन् प्रत्यय तु सर्वेभ्यः धातुभ्यः विहितः अस्ति एव स्त्रियां क्तिन् इति सूत्रेण एतदपि नास्ति क्तिन् प्रत्ययस्य अपवादभूतः कश्चन प्रत्ययः अत्र प्राप्तः किन्तु क्तिन् एव कृतः इति अत्र कार्यं निपातनेन इति अपि वक्तुं न शक्यते यथा प्रत्ययान्तः धातवः वर्तन्ते सन् प्रत्ययान्तः यङ् प्रत्ययान्तः ये धातवः संख्यच् काम्यच् प्रत्ययान्तः ये धातवः तेभ्यः धातुभ्यः स्त्रीत्वविशिष्टभावे क्तिन् प्रत्ययः न भवति अपि तु अप्रत्ययः भवति अप्रत्ययात् इति सूत्रम् अग्रे वयं विचारयिष्यामः अप्रत्ययः भवति किन्तु अत्र ऊति इत्यस्मिन् यदि शब्दे वयं पश्यामः तर्हि अव इति धातुर्वर्तते अयं धातु प्रत्ययान्तः नास्ति निजन्तोऽपि न वर्तते अन्यथा निजन्तात् धातोः युच् प्रत्ययः भवति स्त्रीत्वविशिष्टभावे युच् प्रत्ययः भवति क्तिन् प्रत्ययः न भवति किन्तु अत्र किमपि कार्यम् अनियमेन न दृश्यते नियमेन ऊतिः इति शब्दः निष्पन्नः तर्हि किं कार्यं निपातनेन इति शङ्कायां समाधानं वर्तते अत्र केवलं स्वरनिपातनं वर्तते स्वरस्य निपातनं क्तिन् प्रत्ययः नित् वर्तते नकारस्य इत् संज्ञा भवति यश्च नित् प्रत्ययः भवति सः आदि उदात्तः भवति नित्यादिर्नित्यम् इति सूत्रेण यः क्तिन् प्रत्ययान्तः शब्दः सः आदि उदात्तः भवति किन्तु अत्र निपातनेन अन्तोदात्तत्वं विहितम् अन्तोदात्तत्वस्य निपातनम् अत्र कृतम् इति तावत् विशिष्टं प्रयोजनम् अत्र निपातनस्य न वर्तते स्वरप्रयोजनम् अस्ति किन्तु स्वरप्रयोजनं न तावत् बलवत् प्रयोजनम् अन्तोदात्तत्वविधानाय ऊति इति शब्दः पाणिनिमहर्षिणा निपातितः इति कथमपि भवतु प्रयोजनम् अत्र वर्तते निपातनस्य अन्तोदात्तत्वविधानम् इति प्रथमः शब्दः अभवत् द्वितीयः शब्दः वर्तते यूतिः यू मिश्रणामिश्रणयोः धातोः क्तिन् प्रत्यये कृते सति अत्र दीर्घत्वं निपात्यते ह्रस्वान्तः अयं धातुः आदादिगणस्य यू मिश्रणामिश्रणयोः अस्मात् धातोः क्तिन् प्रत्यये कृते सति युतिः इति रूपं स्यात् किन्तु अत्र दीर्घत्वस्य निपातनं तथा च अन्यत् एकं प्रयोजनं सर्वत्र समानम् अन्तोदात्तत्वकथनम् अन्यथा सर्वत्र आद्युदात्तत्वं प्राप्तम् इणनित्यादिर्नित्यम् इति सूत्रेण किन्तु अत्र निपातनात् अन्तोदात्तत्वं विहितम् यूतिः इति अत्र दीर्घत्वस्य निपातनम् अन्तोदात्तत्वस्य च निपातनम् अत्र अन्यत् कार्यं न वर्तते किमपि अतः विचारस्य नास्ति तावान् अवकाशः ज्यूतिः जू वेगितायां गतौ अयं कस्यापि गणस्य धातुर्न वर्तते सौत्रः अयं धातुः सूत्रे एव अयं धातुः उपलभ्यते धातुपाठे अयं धातुर्न वर्तते पूर्वमपि अस्य धातोः विषये वयं कार्यं कृतवन्तः तत्र जू धातोः विषये किं कार्यम् अस्माभिः कृतं पूर्वकृदन्तप्रकरणे भ्राजभास धूर्विद्युतोर्जी प्रीजुग्रावस्तुवः इति सूत्रेण जू धातोः कर्तृर्थे क्विप् प्रत्ययः विहितः सः धातुः वर्तते सौत्रधातुः सूत्रे भवः सौत्रः अस्मात् धातोः जू धातोः क्तिन् प्रत्ययस्य निपातनं नास्ति क्तिन् प्रत्यये कृते सति अत्र दीर्घत्वं निपात्यते जू धातोः दीर्घत्वं भवति निपातनेन तथा च अन्तोदात्तत्वं जूतिः इति जवनं जूतिः वेगः अयमर्थः भवति जूतिः अस्य शब्दस्य यू धातोः मिश्रणम् अर्थः भवति
यवनं युतिः, अवनं ऊतिः, अवनं रक्षणं, ऊतिः यूतिः मिश्रणं, ज्यूतिः धावनं वेगः, वेगितायां गतो, वेगेन धावनं, वेगेन गमनं, गमनम् इत्युक्ते किं, वेगेन गमनं यदा भवति तदा धावनमेव। केचन चलन्ति वेगेन, धावनवत् एव चलन्ति, तेषां गमनमेव अन्येषां धावनवत् भवति। अस्तु, कथमपि वेगेन गमनम् इत्युक्ते धावनम्, अथवा तेषां स्वभावः वर्तते तादृशं गमनं, वेगेन गमनम्। अयम् अर्थः भवति ज्यूतिः इति शब्दस्य। तृतीयः शब्दः वर्तते सातिः। शो अन्तःकर्मणि इत्यस्मात् धातोः तिन् प्रत्यये कृते सति आदेश उपदेशे शितिसूत्रेण आकारादेशः भवति। धात्वादेः शः सः सा इति प्रकृतिः अस्मात् तिन् प्रत्यये कृते सति साति इति रूपं, सातिः इति रूपं सिद्ध्यत्येव। तर्हि अत्र किं कार्यं निपातनेन इति शङ्कायाम् एकं कार्यम् अत्र निपातनेन वर्तते, विशिष्टम् एकं सामान्यम् अस्ति एव, किन्तु विशिष्टं निपातनस्य प्रयोजनम् अत्र सा धातुः ईकारादेशः प्राप्तः। यदि स्यति मा स्थामित्तिकिति तादौ किति प्रत्यये परे सति शु अन्तःकर्मणि धातोः इकारादेशः प्राप्तः, किन्तु अयम् इकारादेशः अत्र न कृतः। प्राप्तेर्बाधनमेव च, यत् कार्यं प्राप्तं तस्य बाधः अत्र कृतः, यत् कार्यं न प्राप्तं अन्तोदात्तत्वं तद्विहितं तत्कृतम्, अप्राप्तस्य अकृतस्य क्रिया चैव प्राप्तिर्बाधनमेव च। साति इति अत्र इकार अभावः निपात्यते, अन्तोदात्तत्वं च निपात्यते। सातिः, सातिः इत्युक्ते विनाशनम्, अवसानम् अवोपसर्गपूर्वकात् शो धातोः लुट् प्रत्यये कृते सति अवसानम् अयं शब्दः निष्पद्यते। सानं हननं मारणम्, अन्तःकर्मणि इत्युक्ते किं भवति, हननं मारणं हिंसनम्, अयम् अर्थः भवति सातिः इति शब्दस्य। ज्ञातः। पञ्चमः शब्दः वर्तते हेतिः। अत्र हि गतौ धातुर्वर्तते, अस्मात् धातोः तिन् प्रत्यये कृते सति गुणः आदेशः प्राप्तः, गुणः प्राप्तः न वा, सार्वधातुकार धातुकयोः इति सूत्रेण न प्राप्तः। कथं न प्राप्तः, प्राप्तः किन्तु तस्य निषेधः किङ्गिति च इति सूत्रेण निषेधः प्राप्तः। ततोपि अत्र गुणादेशः कृतः, निपातनेन अत्र गुणः कृतः। गुणः न स्यात् ततोपि गुणः निपातनेन कृतः, हेति इति। तदनन्तरम् अन्तोदात्तत्वं तु अस्ति एव, हेतिः। अस्य अर्थः अपि भवति गमनं, हेतिः। गमनं हि गतौ धातुर्वर्तते अयम्, अतः गमनम् अस्यापि अयमेव अर्थः। अन्तिमः षष्ठः शब्दः वर्तते कीर्ति, कीर्तयः। तत्र तु अनेकाः शब्दाः, अतः इतरेतरद्वन्द्वसमासे बहुवचनं प्रयुक्तं। कीर्तयः शब्दः वर्तते कीर्तिः। कीर्ति इत्यत्र धातुर्वर्तते क्रीतसंशब्दने, क्रीतसंशब्दने। अस्मात् धातोः तिन् प्रत्यये कृते सति अत्र वस्तुदृष्ट्या तिन् प्रत्ययः न प्राप्तः। अयं धातुचुरादिगणीयः क्रीतसंशब्दने, अतः अस्मात् धातोः ण्या-श्रन्थो युच् इति सूत्रेण युच् प्रत्ययः प्राप्तः। भावना, धारणा, हारणा इति अत्र यथा युच् प्रत्ययः भवति तथैव क्रीतधातोः अपि स्त्रीत्वविशिष्टभावे युच् प्रत्ययः प्राप्तः, किन्तु युच् प्रत्ययस्य अभावः अत्र निपातितः, युच् प्रत्ययः न कृतः। सामान्यः तिन् प्रत्यये एव कृतः। तिन् प्रत्यये कृते सति पश्यन्तु, एकं कार्यं तु निपातनेन अभवत्, युच् प्रत्ययाभावः, युच् प्रत्ययः अत्र न जातः।
तथा च क्रीत इति धातोः क्तिन् प्रत्यये कृते सति क्रीत ति इति स्थितिः तदनन्तरम् अत्र किं भवति उपधायाश्च इति सूत्रेण उपधाभूतस्य रीकारस्य स्थाने इकारादेशः भवति किति किति प्रत्यये परे सति रीतै धातोः उपधायाश्च क्रमेण सूत्राणि सन्ति इकारादेशे सति कीर्त इति भवति कीर्त अग्रे अस्ति क्तिन् प्रत्ययः तदनन्तरं पुनः अत्र उपधाभूतय रेफ् वर्तते कीर्त इत्यत्र तस्य रेफस्य उपधाभूतस्य इकारस्य दीर्घः भवति उपधायाञ्च इति सूत्रेण हलि च उपधायाञ्च इकः रेफस्य वान्तस्य च उपधायाः इकः दीर्घः स्यात् हलि इति हलि च सूत्रस्य अर्थः अयं धातुः रेफान्तः वकारान्तः वा न वर्तते किन्तु अयं धातु रेफोपधः वर्तते रेफोपधस्य धातोः अपि किं भवति उपधाभूतस्य इकारस्य दीर्घः भवति रेफः उपधायाम् इकार उपधायां न वर्तते ततोपि धातोः उपधाभूतः यः रेफः पश्यन्तु कीर्त का स्थितिः अत्र कीर्त अत्र उपधायां कः वर्णः रेफः वर्णः वर्तते तस्मात् पूर्वः वर्णः वर्तते इकारः तस्य उपधायाञ्च इति सूत्रेण दीर्घः भवति दीर्घे सति कीर्त अग्रे वर्तते क्तिन् प्रत्ययः एकस्य तकारस्य झरोझरि सवर्णे इति सूत्रेण लोपे कृते सति कीर्ति इति शब्दः निष्पन्नः भवति कीर्ति यदि लोपः न क्रियेत चेत् कीर्ति द्वितकार घटितः द्वित्वं कुर्यात् चेत् तकारत्रय घटितः अपि शब्दः भवेत् अनचि इति सूत्रेण द्वित्वे सति कीर्तिः कीर्ति शब्दस्य अर्थः भवति यशः प्रसिद्धिः अयम् अर्थः अत्र किं कार्यं निपातनेन जातम् युच् प्रत्ययस्य अभावः एव निपातितः अत्र क्तिन् प्रत्यय सामान्य प्रत्ययः अपवाद प्रत्ययः अत्र युच् स्यात् किन्तु न कृतः निपातनेन तथा च अन्तोदात्तत्वमपि अत्र निपातितम् इति अनेन प्रकारेण सूत्रे षट् शब्दाः निपातिताः सन्ति पाणिनिमहर्षिणा ज्ञातम् इदानीम् ऊति इत्यत्र अवधातोः उपधायाः वकारस्य च स्थाने ऊठ आदेशविधानाय सूत्रमिदम् अग्रिमं प्रवर्तते ज्वर त्वर श्रीव्यवि मवामुपधायाश्च ज्वर त्वर श्रीव्यवि मवामुपधायाश्च ज्वर त्वर श्रीव्यवि मवाम षष्ठी विभक्तेः बहुवचनम् उपधायाः षष्ठी विभक्ते एकवचनम् च इति अव्ययम् उपधायाः इत्यत्र किं प्रातिपदिकम् उपधा इति प्रातिपदिकम् उपधा इति प्रातिपदिकस्य षष्ठी विभक्तेः एकवचने यकारः कुतः आगच्छति अत्र उपधायाः इत्यत्र यकारः कुतः आगच्छति याडापः याडापः आबन्तस्य प्रातिपदिकस्य किं भवति नहीं अस्मात् परे गित् प्रत्ययानां याट् आगमः भवति आबन्तात् परस्य गितः याडागमः स्यात् उपधायाः एतेषां धातूनाम् उपधायाः वकारस्य च स्थाने ऊठ इति आदेशः स्यात् ज्वर त्वर श्रीव श्रीवि एक निर्देशः वर्तते अत्र श्रीवि अवि अत्रापि एक निर्देशः मव पञ्चधातवः ज्वररोगे त्वरा संभ्रमे श्रीवु गतिशोषणयोः अवरक्षणे मवबन्धने पञ्चधातवः एतेषां पञ्चानां धातूनाम् उपधायाः वकारस्य च स्थाने उपधायाः वकारस्य च स्थाने उभयोः स्थाने अत्र आदेशः एकवर्णात्मकः वर्तते किन्तु स्थानी द्वौ वर्तेते अत्र द्वयोः स्थानिनोः स्थाने
अयम् एकः वर्णात्मकः आदेशः भवति। एकस्य स्थाने अनेक वर्णात्मकः आदेशः कुत्रचित् वयं दृष्टवन्तः भवति। एकस्य वर्णस्य स्थाने अनेक वर्णात्मकः आदेशः। टाङ्गसि गसामिनात्स्यः यथा तत्र टा प्रत्यय आ एव वर्तते, तस्य स्थाने इन आदेशः भवति। अनेकेषां स्थाने एकवर्णात्मकः आदेशः, किन्तु अयम् आदेशः अयम् एतादृश आदेशः अनेकेषां स्थाने एकवर्णात्मकः अयम् आदेशः। एकस्य स्थाने अनेकवर्णात्मकः आदेशः, अनेकेषां स्थाने अनेकवर्णात्मकः आदेशः, अनेकेषां स्थाने एकवर्णात्मकः आदेशः। इत्युक्ते कति प्रकाराः भवितुं शक्नुवन्ति अत्र। स्थानी एकः वर्तते, आदेश अपि एकवर्णात्मकः। स्थानी अनेकवर्णात्मकः, आदेशोऽपि अनेकवर्णात्मकः। स्थानी एकवर्णात्मकः, आदेश अनेकवर्णात्मकः। स्थानी अनेकवर्णात्मकः, आदेश एकवर्णात्मकः इति चत्वारः प्रकाराः भवितुं शक्नुवन्ति। अत्र स्थितिरेतादृशी वर्तते। आदेश स्थानीभूतौ द्वौ वर्णौ, स्थानीभूतौ द्वौ वर्णौ, तयोः द्वयोः स्थानिनोः स्थाने ऊकार इति एकः वर्णात्मकः आदेशः अनेन सूत्रेण विधीयते। येषाम् उपधावकारयोः ऊठ्, येषां धातूनाम् उपधाभूतः यः वर्णः तथा च वकारः, उपधा च वकारश्च, उपधा वकारौ, तयोः उपधा वकारयोः। अत्र अनेन प्रकारेण ज्ञातव्यं यत् उपधाभूत उपधा च वकारः इति। उपधा वकारः न वर्तते, उपधा च वकारश्च इति उभयोः स्थाने, उपधाभूतस्य वर्णस्य स्थाने वकारस्य च स्थाने किं स्यात्, ऊठ् इति आदेशः स्यात्। अनुनासिके परे सति क्विप् प्रत्यये परे सति क्विप् किन् क्विन् तथा च झलादौ कितिङ्गिति प्रत्यये परे सति एतेषां धातूनाम् उभयोः वर्णयोः स्थाने ऊठ् इति आदेशः स्यात्। अत्र लिख्यते ग्रन्थकारेण अतः क्विप्, अतः एव किं भवति, एतेभ्यः धातुभ्यः क्विप् प्रत्ययः भवति। यतः क्विप् प्रत्यये परे सति ऊठ् इति आदेशः विहितः, इत्युक्ते एतेभ्यः धातुभ्यः क्विप् प्रत्ययः भवति इति अनेन सूचितं भवति। क्विप् प्रत्ययः भवति, क्विप् च इति सूत्रं वर्तते एव, किन्तु अत्र क्विप् च इति सूत्रेण कर्तृर्थे भवति क्विप् प्रत्ययः, भावार्थे क्विप् प्रत्ययः तु न भवति। किन्तु अत्र अनयोः स्थाने ऊठ् इति आदेशः विहितः उपधायाः वकारस्य च स्थाने, तेन किं सूचितं भवति, एतेभ्यः धातुभ्यः क्विप् प्रत्ययोऽपि भवति इति अनेन सूचितं भवति। अयं प्रत्ययः वस्तुतः कर्तृर्थे एव, तर्हि किं भवति एव, कर्तृर्थे क्विप् प्रत्ययः तु विहितः अस्ति एव। क्विप् च इति सूत्रेण केभ्यः धातुभ्यः क्विप् प्रत्ययः विहितः, सर्वेभ्यः धातुभ्यः क्विप् प्रत्ययः भवति इति वयं पूर्वमपि पूर्वकृदन्तप्रकरणे अस्य विचारं कृत्वा आगतवन्तः। क्विप् च इति तत्र क्विप् विषये उक्तं न वा, ये केचन प्रत्ययाः अन्येभ्योऽपि दृश्यन्ते इति उक्तं। क्विप् च, क्विप् प्रत्ययः सर्वेभ्यः धातुभ्यः भवति। तस्मिन् स्थले अपि अस्माभिः विचारः कृतः, दृश्यते इति कथनस्य का आवश्यकता अस्ति, तस्य विचारः सम्प्रति न कर्तव्यः, किन्तु क्विप् प्रत्ययः एतेभ्यः सर्वेभ्यः धातुभ्यः भवति, सूत्रस्थेभ्यः धातुभ्यः। यथा प्रथमः धातुर्वर्तते ज्वर्, ज्वर रोगे इत्यस्मात् धातोः क्विप् प्रत्यये सति क्विप् प्रत्ययस्य तु सर्वापहारी लोपः भवति। तस्मिन् परे सति ज्वर धातोः उपधाभूतः कः वर्णः वर्तते, अकारः, तथा च वकारः, ज्वर धातोः उपधाभूत अकारः वकारश्च इति उभयोः वर्णयोः स्थाने ऊकारादेशः भवति।
ज्वर धातोः अकार वकारयोः अपसारणे कृते सति किम् अवशिष्टम्? ज जव ज्र इति अवशिष्टम्। वकारोऽपि गतः अकारोऽपि गतः, ज्र ज्र। इति अवशिष्टः। हम्म, तत्र उभयोः वर्णयोः स्थाने वकारस्य अकारस्य उभयोः स्थाने उकार ऊकारः भवति। ऊकारे सति जूर् हम्म, किमभवत्? जूर् जूर्। ऊठ् इति तत्र दीर्घान्तः वर्तते आदेशः। जूर् इति प्रातिपदिकम्। कृत् तद्धित् समासाश्च सूत्रेण प्रातिपदिकसंज्ञायां सत्यां स्वादिप्रत्यये सुप्रत्ययः आगच्छति। सुप्रत्ययस्य हलग्याभ्ये दीर्घासुतिस्य पृक्तं हल्। सूत्रेण लोपः भवति। हम्म, इदानीं अवशिष्टः वर्तते जुर्। जुर् जूर् इति अवशिष्टः। तत्र अयं जूर् इति रेफः पदान्ते वर्तते। तस्य स्थाने खरवसानेर्विसर्जनीयः इति सूत्रेण विसर्गे सति जूः जूः ज्वरति इति जूः ज्वरति इत्युक्ते यः रुग्णः अस्ति स भवति जूः। जूः रुग्णः रोगी। हम्म, जूः जुरौ जुरा जूरः जूरं जूरौ जूरः जूरा जूर्भ्यां जूर्भिः अनेन प्रकारेण। अग्रे त्वर धातुर्वर्तते। अस्मात् धातुः अपि क्विप् प्रत्यये कृते सति उपधाभूतस्य अकारस्य च स्थाने ऊकारादेशे सति तूर् इति भवति प्रातिपदिकम्। तस्य प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने तूः तूः त्वरते इति तूः। यः शीघ्रकारी वर्तते, शीघ्रतां करोति, कस्मिन्नपि कार्ये वेगं प्रदर्शयति, वेगेन तत् कार्यं करोति, स भवति तूः इति। एतत् सम्यक् अपि वर्तते, असम्यक् अपि वर्तते। किञ्चित् कार्यं शीघ्रेण कृते सति सम्यक् भवति, कस्मिंश्चित् कार्ये विलम्बः एव कर्तव्यः भवति। तूः इति त्वरते इति तूः। शुभस्य शीघ्रम् अशुभस्य कालहरणम् इति उक्तमस्ति वा? कार्यं यदि सम्यक् वर्तते तर्हि तत्र विचारः न कर्तव्यः, तुरंत करना। शीघ्रं तत् कार्यं कर्तव्यं। यदि कार्यम् अनुचितं वर्तते तर्हि तत्र विलम्बः कर्तव्यः, करिष्यामि श्वः परश्वः इति विलम्बः। तूः त्वरते इति तूः। तृतीयः धातुर्वर्तते स्रिव्। स्रिव गतिशोषणयोः स्रिवु क्विप् प्रत्यये भवति, तस्य सर्वथा लोपः। पुनः ज्वरत्वर श्रिव्यभिमवामुपधायाश्च सूत्रेण उपधावकारयोः स्थाने ऊठ आदेशे सति किं भवति? स्रू स्रू इति प्रातिपदिकम्। तस्य प्रथमा विभक्ते एकवचने स्रूः स्रूः इत्युक्ते स्रिव्यति इति स्रूः। स्रिव्यति इत्युक्ते यः गच्छति वः अथवा शुष्यति, शुष्कः भवति स्रूः। तथैव भवति यः चिन्तया बह्वी चिन्ता वर्तते सर्वस्य जगतः, भारं तु अहमेव वहामि इति मनसि विचार्य यः शुष्कः भवति सः स्रूः। अवधातोः क्विप् प्रत्यये कृते सति तस्य च सर्वथा लोपे सति अव इत्यत्र सर्वस्य अङ्गस्य स्थाने प्रकृतेः स्थाने एव ऊकारादेशः भवति। प्रथमा विभक्ते एकवचने रूपं भवति ऊः। ऊः इत्युक्ते अवति इति ऊः। यः रक्षकः वर्तते स भवति ऊः। तदनन्तरम् अन्तिमः धातुर्वर्तते मव धातुः। मव बन्धने अस्मात् धातोः क्विप् प्रत्यये कृते सति तस्य लोपे सति तथा च उपधा वकारयोः स्थाने ऊकार आदेशे सति भवति मू इति प्रातिपदिकम्। मू इति प्रातिपदिकस्य प्रथमायाः एकवचने रूपं भवति मोः इति रूपम्। अस्य प्रातिपदिकस्य पञ्चमी विभक्ते एकवचने किं रूपं? मोह सम्यक् कार्यमस्ति अतः शीघ्रतां करोति। मू इति प्रातिपदिकम्। अग्रे ज्ञे वर्तते, किं रूपं सिद्धेत? चतुर्थी पंचमी चतुर्थी चतुर्थी विभक्ते एकवचने मूः। अग्रे द्विवचने किं भवति?
मुवौ मुवः अचिष्णु धातु भ्रुवां योरि यङ्गु वङ्गौ सूत्रेण वङ्गादेशः भवति। अयं धातु वर्तते प्रातिपदिकं वा धातु। मो इति प्रातिपदिकमस्ति धातुर्वा प्रातिपदिकं तर्हि प्रातिपदिकस्य वङ्गादेशः स्यात् अचिष्णु धातु भ्रुवां योरि यङ्गु वङ्गौ सूत्रेण। तर्हि कथं रूपम् अस्य भविष्यति मुहुः अग्रे औ प्रत्यये आगते सति तु अत्र इको एनजि सूत्रेण यनादेश एव स्यात्। किम् पूर्वसवर्णदीर्घस्य तु दीर्घाज्जसि च इति सूत्रेण निषेधः। तर्हि किम् इको एनचि सूत्रेण यणादेशे सति वौ इति रूपं स्यात्। किं वौ इति रूपं कर्तव्यं मुवौ इति वा रूपं कर्तव्यं किम् सर्वत्र अयं विचारः कर्तव्यः। सर्वत्र किं स्रिवु तत्र किमस्ति स्रुवौ उ तत्रापि उ वौ तु तत्र त्वर धातुर्वर्तते तत्र तु भवति तुरौ तुः तुरौ तुरः दीर्घस्तु वर्तते एव। हाँ तर्हि अत्र मुः अग्रे किं भवति द्विवचने रूपं मुः मवति इति मुः यः बन्धकः वर्तते बध्नाति स भवति मुः मोह यथा भवति येन मनुष्यः बद्धः भवति आसक्तः भवति मुः। पिप् प्रत्ययान्तः शब्दाः धातुत्वं न जहति किं तत्र पिप् विजन्ताः धातुत्वं न जहति अतः अयं धातु अपि वर्तते। धातुत्वात् अचिष्णु धातु भ्रुवां योरि यङ्गु वङ्गौ इति सूत्रेण भवत्येव अत्र वङ्गादेशः। वङ्गादेशे सति मुवे मुवौ मुवः मुवं मुवौ मुवः। तर्हि चतुर्थी एकवचने किं रूपं मुवे मुवे यं पश्यन्ति जनाः चित्रपटं मूवी। पंचमी विभक्ति एकवचने किं रूपं चतुर्थी विभक्ति एकवचने किं रूपम् अभवत् मुवे मुवे। अग्रे मूभ्यां मूभ्यां मूभ्यः पंचमी विभक्ति एकवचने भो दीर्घकर्ण मोह मुवः मुवङ्गादेशे सति किं तत्र मुव अग्रे गस् भवति मुवः गसि मुवः मूभ्यां मूभ्यः मुवः मूभ्यां मूभ्यः मुवः मुवोः मुवां मुवि मुवोः मूषु हे मूः हे मुवौ हे मुवः अभवत् सूत्रम्। अग्रे ईश धातुः इच्छा इति निपातनाय सूत्रं वर्तते इच्छा इच्छा प्रथमा विभक्तेः एकवचनम्। ईश धातोः ईशेर् निपातोऽयम् ईश धातुः निपातनम् अत्र कृतमस्ति। कः प्रत्ययः अत्र निपातनेन भवति इति भवति अत्र जिज्ञासा। श प्रत्यय भवति क्रियः श च उपरिष्टात् श इत्यस्य अनुवर्तनम् आगच्छति। इषु इच्छायाम् इति धातोः श प्रत्यये कृते सति श प्रत्ययस्य आकारः अवशिष्यते श प्रत्ययस्य आकारः अवशिष्टः। इषु गमि अमां छः इति सूत्रेण अत्र छकारादेशः भवति। छे च सूत्रेण तुकागमः भवति। स्तोष्टुनाष्टु सूत्रेण ष्टुत्वं भवति। इच्छ अग्रे श प्रत्ययस्य आकारः मेलयित्वा भवति इच्छ टापि कृते सति इच्छा शब्दः निष्पन्नः भवति अत्र स्त्रीत्वविशिष्टभावे इच्छा। एषणम् इच्छा चाह अपेक्षा अस्मिन् अर्थे अयम् इच्छा इति शब्दः निपातितः।
अस्य निपातनं कृतमस्ति। अत्रापि स्वरस्यैव किमपि प्रयोजनम्। अन्यथा यदि सूत्रेण श प्रत्ययः स्यात् तर्हि तु रूपसिद्धिः तु भवत्येव नियमानुसारेण। इच्छा इत्यत्र का आवश्यकता निपातनकरणस्य इति भवति न वा शङ्का। अतः अत्र निपातनेन किं साधितम् इति वर्तते जिज्ञासा। अस्मिन् विषये न विचारितम्, अनन्तरं वक्ष्यामि। यतः किं तत्र उदात्तः इति अनुवर्तनम् आगच्छति। उदात्तस्य अनुवर्तनम् अन्तोदात्तता भवति। अन्तोदात्तस्तत्त्वस्यैव निपातनम् अत्र अपि बोद्धव्यम्। ईश धातोः तीन प्रत्यये कृते सति इष्टिः इति तु रूपं भवेत्। इष्टि इति रूपं भवति, किन्तु ईश धातोः न भवति। तद्रूपं कस्य धातुः वर्तते? यज देवपूजासङ्गतिकरणदानेषु इति धातोः इष्टिः इति रूपं भवति क्तिन् प्रत्ययान्तम्। ईषु इच्छायाम् इत्यस्य धातोः इष्टि इति रूपं न भवति क्तिन् प्रत्यये, अपि तु अत्र श एव प्रत्ययः भवति। स्त्री अधिकारे किं वर्तते? अपवादप्रत्ययाः उत्सर्गस्य नित्यं बाधकाः भवन्ति। असरूप अपवादप्रत्ययाः उत्सर्गस्य नित्यं बाधकाः भवन्ति। तेन अत्र श इति प्रत्ययेन क्तिन् प्रत्ययस्य सर्वथा बाधः भवति। ईश धातोः क्तिन् प्रत्ययः न भवति, ईश धातोः श प्रत्ययः एव भवति। श प्रत्यये कृते सति अत्र अन्तोदात्तत्वम् अपि निपात्यते इति। अस्तु, इदानीं तु अहं तथैव वदन्नस्मि, दृष्ट्वा अहं वदिष्यामि अस्मिन् विषये। इच्छा इत्यत्र निपातनेन किं कार्यं साधितम् इत्यस्मिन् विषये विचारयिष्यामः। एतावत्पर्यन्तं तु ज्ञातं। इच्छा इति शब्दः पाणिनिमहर्षिणा निपातितः। अग्रे अप्रत्ययात्। अ इति प्रथमाविभक्ते एकवचनं, लुप्तप्रथमा वर्तते। प्रत्ययात् पञ्चमीविभक्तेः एकवचनं। प्रत्ययग्रहणे नास्ति तस्य आवश्यकता वस्तुदृष्ट्या, यतः धातोः इति अधिकारः वर्तते, तस्य विशेषणं वर्तते प्रत्ययात् इति। तेन एन विधिस् तदन्तस्य इति सूत्रेण तदन्तविधिर्भवति। अतः प्रत्ययान्तेभ्यः धातुभ्यः ये प्रत्ययान्तः धातवः सन्ति, जानन्ति भवन्तः प्रत्ययान्ताः धातवः के? कञ्चन धातुं जानाति भवान्? कश्चन प्रत्ययान्तः धातुः जानासि? प्रत्ययान्तं धातुं इति प्रत्ययान्तः धातवः सनाद्यन्ता धातवः इति सूत्रेण येषां धातुसंज्ञा भवति ते प्रत्ययान्तः धातवः सन्ति। तेभ्यः धातुभ्यः स्त्रीत्वविशिष्टभावे अनेन सूत्रेण अकार प्रत्ययः विधीयते। प्रत्ययान्तेभ्यः धातुभ्यः स्त्रियाम् अकारः प्रत्ययः स्यात्। प्रत्ययान्तेभ्यः सर्वेभ्यः धातुभ्यः स्त्रीत्वविशिष्टभावे अकार प्रत्ययः स्यात्। उदाहरणं डुक्रीकरणे अस्मात् धातोः सन् प्रत्यये कृते सति चिकीर्ष इति धातुः भवति। क्री इति धातुः सन् प्रत्ययः अज्झनगमां सनि सूत्रेण दीर्घः भवति। तदनन्तरं रीतै धातुः सूत्रेण इकारादेशः भवति। तथा च हलिच सूत्रेण दीर्घः भवति। कीर् कीर् कुहोश्चुः ह्रस्वः चिकीर् सन् प्रत्ययः चिकीर्ष। अस्मात् धातोः स्त्रीत्वविशिष्टभावे प्रकृतेन सूत्रेण अकार प्रत्ययः विधीयते। चिकीर्ष इत्यस्मात् धातोः अकारः प्रत्ययः भवति स्त्रीत्वविशिष्टभावे। अकारे प्रत्यये सति चिकीर्ष अग्रे अ इति प्रत्ययः। अ इति प्रत्ययः सार्वधातुकप्रत्ययः आर्धातुकः वा? कीदृशः अस्ति अयं प्रत्ययः? अ इति प्रत्ययः
आर्धातु आर्धातुकः वर्तते, आर्धातुकः अस्ति। धातोः विहितः वर्तते, तिङ्क्षिद्भ्यो भिन्नः अस्ति। अस्मिन् अ इति प्रत्यये परे सति पूर्वस्य अकारस्य लोपः भवति, अतो लोप इति सूत्रेण। आर्धधातुकोपदेशे यद् अदन्तं तस्यातो लोपः आर्धधातुके इति सूत्रेण सन् प्रत्ययस्य यः अकारः तस्य लोपे सति चिकीर्ष हलन्तम् अङ्गम् अकारे प्रत्ययुजिते सति चिकीर्ष इति प्रातिपदिकं, किन्तु अत्र स्त्रित्वविशिष्टभावः वर्तते, तेन अजाद्यतः जतष्टाप् इति सूत्रेण टाप् भवति। यद्यपि अकारः प्रत्ययः पूर्वं विहितः एव स्त्रित्वविशिष्टभावे, तर्हि पुनः टाप् करणस्य का आवश्यकता इति भवति शङ्का। अत्र पूर्वम् अपि अस्माभिः विचारितम् अस्मिन् विषये। तिन्नादि प्रत्ययैः किं भवति, स्त्रित्वम् आगच्छति। धातुः पूर्वं क्रियावाचकः आसीत्, क्रियावाचकेषु धातुषु पुंस्त्वं वर्तते, स्त्रित्वं वा नपुंसकत्वं वा? धातौ किं लिङ्गं? लिङ्गं नास्ति, लिङ्गं द्रव्ये वर्तते। लिङ्गं कुत्र वर्तते? द्रव्येषु। लिङ्गसङ्ख्यान्वयित्वं द्रव्यत्वम् इति तु द्रव्यस्य लक्षणं। धातोः प्रत्यये सति किं भवति, क्तिन् प्रत्ययः यथा भवति धातोः, अथवा अस्मिन् स्त्रियां क्तिन् इत्यस्मिन् अधिकारे कारे अपरे अपि ये प्रत्ययाः भवन्ति, तेन धातौ स्त्रित्वम् आगच्छति। धातु किम् आगच्छति? स्त्रित्वम् आगच्छति। स्त्रित्वम् आगच्छति, किन्तु स्त्रित्वम् अभिव्यक्तं नास्ति। स्त्रित्वं तत्र प्रकटः न वर्तते। तस्य अभिव्यक्त्यर्थं टापादयः प्रत्ययाः भवन्ति अभिव्यक्तेः कृते। तर्हि किं क्तिन् प्रत्ययान्तात् अपि कश्चन स्त्रित्वस्य अभिव्यञ्जनाय प्रत्ययः अस्ति वा? कृतिः इत्यस्मात् अनन्तरः कश्चन स्त्रित्वस्य अभिव्यक्त्यर्थं प्रत्ययः विहितः? तर्हि अत्र का आवश्यकता? तत्र नास्ति आवश्यकता, अत्र का आवश्यकता? तर्हि एतत् समानताया विचारः अत्र न कर्तव्यः। यत्र प्रत्यय उपलब्धः तत्र स्त्रित्वम् अभिव्यज्यते तेन प्रत्ययेन। यत्र प्रत्ययः नास्ति तत्र आवश्यकता न वर्तते। तीन प्रत्ययान्तात् अपरः प्रत्ययः न भवति। अन्यः कश्चन प्रत्ययः तत्र पाणिनीयव्याकरणे उपलब्धः न वर्तते, तेन न भवति तत्र प्रत्ययः। किन्तु यत्र स्त्रित्वस्य अभिव्यञ्जनाय प्रत्ययः उपलब्धः वर्तते चेत् तत्र प्रत्ययः कर्तव्यः इति वर्तते। अत्र तत्र कथम् अत्र कथम् इति अत्र न द्रष्टव्यं। शास्त्रस्य केचन नियमाः वर्तन्ते, तेषां नियमानुसारेण एव ये तत्र नियमाः, तदनुसारेण एव अस्माभिः विचारः कर्तव्यः भवति। कुत्रचित् न वर्तते स्त्रित्व अभिव्यक्त्यर्थं प्रत्यय, कुत्रचित् वर्तते। अत्र अस्ति टाप् प्रत्यय अत्र भवति। चिकीर्ष अग्रे टाप् प्रत्ययस्य आकार अवशिष्यते, तदनन्तरं सवर्णे दीर्घे सति चिकीर्षा इति प्रातिपदिकं सम्पद्यते। प्रथमायाः एकवचने सुप्रत्यये कृते सति सुप्रत्ययस्य लोपः भवति। हलङ्ग्याभ्यो दीर्घासुतिस्य कृतं चिकीर्षा। अनेनैव प्रकारेण जिज्ञासा, ज्ञातुमिच्छा, जिज्ञासा, बोद्धुमिच्छा, बुभुत्सा, बुभुत्सा, पातुमिच्छा, पिपासा, मुक्तुमिच्छा, मुमुक्षा, जीवितुमिच्छा, जिजीविषा, जिजीविषा, जेतुमिच्छा, जिगीषा, विजिगीषा इति तत्र भवन्ति रूपाणि। तर्हि अनन्तरं गन्तुमिच्छा, जिगमिषा, गन्तुमिच्छा, जिगमिषा, हर्तुमिच्छा, जिहीर्षा। तथा च एकम् इतोपि उदाहरणं ग्रन्थकारेण दत्तं काम्यच् प्रत्ययान्तस्य। आत्मनः पुत्रं काम्यति इति पुत्र काम्यति, पुत्र काम्य अयं धातु वर्तते। केन सूत्रेण धातु संज्ञा?
सनाद्यन्ता धातवः इति सूत्रेण पुत्रकाम्य अयं प्रत्ययान्तः धातुः जी अतः अस्मात् धातोः स्त्रित्वविशिष्टभावे अकार अकार प्रत्यय भवति। अतो लोपः सूत्रेण काम्यच् प्रत्ययस्य अकारस्य लोपः भवति। तदनन्तरम् अजाद्यतश्टाप् सूत्रेण टाप् दीर्घे सति पुत्रकाम्या इति प्रातिपदिकं प्रथमाया एकवचने पुत्रकाम्या इति भवति। पुत्रस्य इच्छा पुत्रकाम्या पुत्रकाम्या इति। यः धातु हलन्तः वर्तते गुरुमान् वर्तते, गुरुमान् वर्तते हलन्तश्च वर्तते, तस्मात् धातोः अपि स्त्रित्वविशिष्टभावे अकार प्रत्यय विधानाय सूत्रं वर्तते गुरोश्च हलः। गुरोश्च हलः गुरोः पंचमी विभक्तेः एकवचनं एकवचनं। च इति अव्ययम्, हलः पंचमी विभक्ते एकवचनम्। गुरुः धातुः इत्युक्ते गुरुमान् अयम् अर्थः अत्र कर्तव्यः। गुरुः धातु इत्युक्ते गुरुवर्णेन युक्तः वर्तते। गुरुसंज्ञा कस्य भवति, केन सूत्रेण भवति? संयोगे गुरुः दीर्घञ्च सूत्रेण गुरुसंज्ञा भवति। यः धातु गुरुमान् वर्तते इत्युक्ते यस्मिन् धातौ कश्चन गुरुसंज्ञकः वर्णः वर्तते तस्मात् धातुः। तथा च द्वितीयमपि अत्र निमित्तम् अपेक्षितमस्ति हलन्तः। यः धातुः हलन्तः वर्तते। हल् इति धातोः विशेषणं, गुरुः इति अपि धातोः विशेषणं। हल् इति विशेषणात् तदन्तविधिर्भवति हलन्तात् धातोः। ये अत्र गुरुवन्तात् इति अत्र न, तत्र तदन्तविधिर्कर्तव्या। गुरु अन्ते वर्तते यस्य धातुः, अयम् अर्थः अत्र नास्ति। अत्रापि भवत्येव सर्वेषां मनसि शङ्का, हलः अत्र तदन्तविधिः, तर्हि गुरोः इत्यत्र तदन्तविधिः कथं न क्रियते इति अत्र शङ्का न कर्तव्या भवति। यत् व्याख्याकाराः यथा व्याख्यान्ति, यथा व्याख्यानं कुर्वन्ति तदनुसारेण अस्माभिः अनुकरणं कर्तव्यं भवति। तत्र यथा तथैव अत्र भवेत् इति अत्र समानतायाः अपेक्षा न कर्तव्या भवति। गुरुः इति धातोरेव विशेषणं, किन्तु तत्र गुरुवर्णान्तः यः धातुः अयम् अर्थः न कर्तव्यः, अत्र अपितु गुरुमान् यः धातुर्भवति, यस्य धातोः अन्ते गुरुवर्णः वर्तते तु न। हाँ, अभी एतदपि वर्तते, अत्र तु विचारः एव कर्तव्यः। यः धातुः हलन्तः भवति, यः धातुः हलन्तः भवति सः गुरुवर्णान्तः भवितुं शक्नोति? सः गुरुवर्णान्तः कथं भवेत्? गुरुसंज्ञा व्यञ्जनस्य भवति स्वरस्य वा? स्वरस्य भवति न वा? गुरुसंज्ञा कस्य भवति? स्वरस्य भवति। व्यञ्जनस्य भवति? व्यञ्जनस्य, व्यञ्जनानां गुरुसंज्ञा न वर्तते स्वराणाम्। अतः यदि गुरुवर्णान्तात् धातुः इति उक्ते सति हलन्तात् इति कथं? हलन्तात् इति उक्ते सति गुरुवर्णान्तात् इति कथम् इति विरोधः स्यात् न वा अत्र? अतः सूत्रस्य अर्थः वर्तते यः धातुः गुरुमान् वर्तते, यस्मिन् धातौ गुरुसंज्ञकः वर्णः वर्तते, तथा च हलन्तः यः धातुर्वर्तते तस्मात् धातोः स्त्रियाम् अकारः प्रत्ययः स्यात्। यथा ईह चेष्टायां धातुर्वर्तते, ईह चेष्टायाम्, ईह हलन्तः वर्तते धातुः। ई अत्र ईकारः दीर्घः वर्तते, तेन गुरुसंज्ञकः अस्ति। ईह अयं धातुः। अस्मात् धातोः स्त्रित्वविशिष्टभावे किं भवति? अकार प्रत्ययः भवति। अकार प्रत्यये सति ईह अजाद्यतश्टाप् सूत्रेण टाप् प्रत्यये कृते सति सवर्ण दीर्घे सति ईहा इति रूपं किं भवति? ईहा इति प्रातिपदिकस्य प्रथमायाः एकवचने किं रूपम्? ईहा। ईहा इत्युक्ते चेष्टा, इह चेष्टायाम्, इह चेष्टा। अत्रापि अनेनैव सूत्रेण अकार प्रत्ययः चेष्टते, चेष्टा। चेष्टा शब्दस्य कः अर्थः? शारीरिकी क्रिया एव भवति चेष्टा। ईक्षते, ईक्ष संदर्शने, ईक्षा शब्दस्य अर्थः ईक्षणं, दर्शनम्, ईक्षा। भिक्षा
भिक्ष धातो अकार प्रत्यय कृते सति भिक्षा भिक्षा इति रूपम् हिसि हिंसायां धातोः हिंसा इति रूपं भवति हिंसा गुरुमान् वर्तते धातुः नुमागमे सति हिंसा वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्यरेव च वाञ्छा क्रीडा क्रीड धातुः अकार प्रत्यय कृते सति क्रीडा। क्रीडा भाष धातुः अकारे प्रत्यय कृते सति भाषा इति बहवः दृष्टान्ता बहूनि उदाहरणानि सन्ति विचारः तु भवद्भिः कर्तव्यः अस्मिन् विषये एकं सूत्रं पुनरपि विचारयामः ण्यश्रन्थो युच् न्यासश्रन्थो युच् ण्यश्रन्थः पंचमी विभक्तेः एकवचनम्। एकवचनं युच् प्रथमा विभक्तेः एकवचनम् अणिच च आश्च श्रन्थश्च श्रन्थश्च एतेषां समाहारः ण्यश्रन्थ ण्यश्रन्थ अस्य पंचमी विभक्ते एकवचने रूपं वर्तते ण्यश्रन्थः न्यासश्रन्थः णि इति धातोः विशेषणं वर्तते प्रत्ययः वर्तते तेन प्रत्ययेन प्रत्ययान्तस्य ग्रहणं भवति णि इत्युक्ते निजन्तात् धातोः णिच् प्रत्ययान्तात् धातु धातोः आसु उपवेशने आस धातोः श्रन्थ धातोश्च स्त्रीत्वविशिष्टभावे युच् प्रत्ययः स्यात् यथा चुरादिगणस्य धातुर्वर्तते चोरी क धातुर्वर्तते चोरी। चोरी चोरी अस्य धातुसंज्ञा सनाद्यन्त धातोः सूत्रेण भवति चोरी चोरी अस्मात् धातोः पूर्वं कः प्रत्ययः प्राप्तः अप्रत्ययात् इति सूत्रेण अप्रत्ययः प्राप्तः प्रत्ययान्तः अयं धातुः वर्तते अतः किन्तु अनेन सूत्रेण युच् प्रत्ययः विहितः अतः इदं सूत्रं युच् प्रत्ययस्य अपवादभूतं वर्तते पश्यन्तु घय प्रत्ययस्य अपवादभूतः क्तिन् क्तिन् प्रत्ययस्य अपवादभूतः अकारः अकारस्य अपवादभूतः युच् इति अत्र युच् प्रत्ययः भवति अत्र उदाहरणं तु दत्तमस्ति कारी कारी इति निजन्तः धातुः अस्मात् धातोः युच् प्रत्यय कृते सति कारी यु युच् प्रत्ययस्य यु अवशिष्यते यु इत्यस्य स्थाने कः आदेशः भवति अन् यु इत्यस्य स्थाने अन् केन सूत्रेण एते वदन्ति अतः त्वं वदसि वा युवोर्नाको युवोरणाकौ इति सूत्रेण किं भवति यु इत्यस्य स्थाने अन आदेशः भवति धातुः कः वर्तते कारी कारी। कारी अग्रे वर्तते अन अन् युच् प्रत्ययस्य यु इत्यस्य स्थाने अन इति आदेशे सति कारी अन सार्वधातुक आर्धधातुकयोः सूत्रेण गुणः प्राप्तः किन्तु न भवति यतः अत्र कारी इत्यत्र यः णिच् वर्तते तस्य लोपः भवति केन सूत्रेण लोपः भवति णेरणिटि इति सूत्रेण लोपे सति कार् अग्रे अन कारण अट्कुपाङ्गं व्यवायेपि सूत्रेण अनत्वं भवति कारण अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्यये कृते सति सवर्णदीर्घे च सति कारणा इति प्रातिपदिकम् अस्य प्रथमा विभक्तेः एकवचने रूपं भवति कारणा कारणे कारणाः कारणां कारणे कारणाः कारणया कारणाभ्यां कारणाभिः कारणे चतुर्थी विभक्ति एकवचने किं रूपं कारणै कारणै पुनः एकवारं कारणाय कारणाय किं रूपं कारणायै कारणायै कारणाभ्यां कारणाभ्यः कारणायाः कारणाभ्यां कारणाभ्यः अनेन प्रकारेण भवन्ति अस्य रूपाणि कारणा कारणा इत्युक्ते कराणा अयमर्थः यथा कारयति धातुर्वर्तते कारयति धातुः अर्थः वर्तते कराणा कारणा इत्युक्ते कराणा भावना भावी धातोः युच् प्रत्यये कृते सति भावना धारणा
गणना गणनां करोतु गणना इति गणना इति गणसङ्ख्यानि तस्य किं वर्तते गणनाकरणम् इत्युक्ते सङ्ख्याकरणं कति सङ्ख्या तस्य वर्तते तस्य परीक्षणं सान्त्वना शब्दः श्रुतः अस्ति न वा सान्त्वना सः तं सान्त्वयति सान्त्वनां ददाति सान्त्वना बोधनं सान्त्वना शब्दस्य अर्थः कः भवति समझाना लक्षणा लक्षि धातुः युच् प्रत्यये कृते सति लक्षणा कमुकान्तौ धातु कमेर्निङ् भवति अस्मात् धातु युचि प्रत्यये कृते सति कामना इति शब्दः निष्पद्यते आस धातु अपि युच् प्रत्यये विहितः सूत्रेण आस धातुः युचि प्रत्यये कृते सति किं भवति आसना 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 इत्युक्ते अस्य अर्थः कः वर्तते आसनम् आसना बैठना आसनम् आसनम् इत्यत्र यः ल्युट् प्रत्ययः स कस्मिन् अर्थे भवति प्रसङ्गं दृष्ट्वा आसनम् आस्यते अस्मिन् इति आसनम् इति किं वर्तते यस्मिन् अहम् उपविष्टः अस्मि तत् किम् अस्ति आसनम् आस्यते उपविश्यते अस्मिन् इति आसनं वा केवलं आसना इति आसनं आसः इति आसनम् इति कृते सति केवलम् उपवेशनं वैष्णा अयमेव अर्थः भवति ज्ञातं न वा एतत् ज्ञातम् आसना शब्दस्य अर्थः उपवेशनं बैठना इति अयमेव अर्थः स्त्रीत्वविशिष्टभावे वर्तते प्रत्ययः श्रन्थ धातु अपि प्रकृतेन सूत्रेण युच् प्रत्यये भवति युच् प्रत्यये सति तत्र अण आदेशः श्रन्थना इति शब्दः भवति टाप् इत्यादि कार्याणि कृत्वा श्रन्थना श्रन्थना इत्युक्ते श्रन्थ धातुः श्रथनाति श्रन्थ धातुः अर्थः भवति मोचनं ढीलाकरणा श्रन्थ धातुः अर्थः ढीलाकरणा श्रन्थना अस्य अर्थः वर्तते ईषद् मोचनं ढीलाकरणा अस्मात् धातोः अपि अनेन सूत्रेण युच् प्रत्ययः अभवत् अत्रापि कः प्रत्ययः प्राप्तः अकार प्रत्ययः ध्यानम् अत्र दातव्यं निजन्तात् धातोः अप्रत्ययात् इति सूत्रेण अप्रत्ययः प्राप्तः आस धातोः श्रन्थ धातोश्च गुरोश्च हलः इति सूत्रेण अप्रत्ययः प्राप्तः इति अकार प्रत्ययस्य बाधकम् इदं सूत्रं वर्तते युच् प्रत्यय विधायकम् अतः वृत्तौ किं लिखितम् अकारस्य अपवादः अप्रत्ययस्य अपवादभूतम् इदं सूत्रं वर्तते कारणा हारणा अग्रे वर्तते सरलता किन्तु ततोपि अनन्तरं वयं विचारयिष्यामः अस्ति सरलम् अन्यथा उच्चारयन्तु सूत्राणि सूत्रद्वयं नपुंसके भावेक्तः नपुंसके सप्तमी भक्ते एकवचनं भावे सप्तमी भक्ते एकवचनं तः इति अव्ययम् प्रथमा विभक्ते एकवचनं ल्युट् प्रथमा विभक्ते एकवचनं च इति अव्ययम् नपुंसकत्व विशिष्ट भावे यदा स्त्रीत्व विशिष्ट भावे तिन्नादि प्रत्ययानां विचारं वयं कृतवन्तः तथैव नपुंसकत्व विशिष्ट भावे तः प्रत्ययः स्यात् ल्युट् प्रत्ययोपि स्यात् प्रत्ययद्वयं भवति यथा हस धातुर्वर्तते हस धातोः क्त प्रत्यये कृते सति हस् त आर्धातुकस्य वलादेः सूत्रेण इडागमः भवति हसित नपुंसकत्व विशिष्ट भावे अयं प्रत्ययः अतः अत्र किं भवति नपुंसकलिङ्गमेव भवति हसितं हसितम् इत्युक्ते हसनं क्त प्रत्यये सति हसितम् इति रूपं भवति ल्युट् प्रत्यये कृते सति हसनं हसितं हसनं शयितं शयनं रुदितं रोदनम् इति ज्वलितं ज्वलनं गतं गमनं प्रलपितं प्रलपनम् अनेन प्रकारेण भवति अत्र उक्तं वचनं श्रुतं श्रवणम्
कथनम् इत्यत्र किं भवति? कथितं कथनं। मतं वदनं मननं। मन धातोः क्त प्रत्यय कृते सति मतं भवति रूपं। ल्युट् प्रत्यय कृते सति मननं। कृतं करणं करणं। स्थितं स्थानं तत्र स्थितं किं तत्र स्थापितं स्थापनं। स्थापितं स्थापनं। स्थापि धातु नपुंसकत्व विशिष्ट भावे क्त प्रत्यये ल्युट् प्रत्यय वा कृते सति स्थापितं स्थापनम् इति भवति अत्र। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।